ओम शानी देव सविता दुरितानि परासुवा यद्द्रम तन्नासुवा ओम हिरण्यगर्भ समावर्तताग्रे भूतस्य जाता पतिरेक आसीत् सदाधारिजविन्यामुतेम कस्मै देवाय हविष विधेम ॐ ह्य आत्मदा बलदा यस्य विश्व उपासते कशिशं यस्य देवः यस्य छायाः अमृतं यस्य मृत्योः कस्मै देवाय हविषा विधेम ओम येन द्यौरुग्रह पृथ्वी च दृढा येन स्वैस्तभितं येन नाकः योऽन्तरिक्षेऽजसो विमान कस्मै देवाय हविषा विधेम ओम प्रजापते न त्वदेतानन्यो विश्वाजातानि परिता बभूव यत्कामास्तेजुमसनोऽस्तु वयं श्यामपतयोरयीणाम् ॐ सानो बन्धुर्जनितः सविधाता धामानि वेदभुवनानि विश्वा यत्र देवाः अमृतमहनशान स्थितिति ये धावन्नध्यरयन्ताम् ॐ अग्नेनय सुभधाराय अस्मान् विश्वानि देव वयुनानि विद्वान् युयोधस्मज्जूनाणमेनो भूयिष्ठान्ते नमा उक्तिं विधेमः।